रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमू रामाय तस्मै नमः। रामात् नास्ति परायणं परतरम् रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर। नमः सर्वेभ्यः। मम शब्दः श्रूयते? श्रूयते। सर्वेभ्यः शुभ संध्या। कथं सन्ति सर्वे? सर्वे कुशलिनः सन्ति वा? सर्वे सम्यक् सन्ति? आमां सम्यक्। भवान् कथमस्ति महोदय? अहं सम्यक् अस्मि, अहं सम्यक् अस्मि। अद्य कोऽपि नूतनः अस्ति वा? प्रायः आं चित्रिता महोदय। महोदय नूतना अस्ति भवती। स्वपरिचयं किञ्चित् ददातु। बङ्गभाषया अपि भवितुमर्हति। मम नाम चित्रितमण्डलः। हम्म, मम जनकस्य नाम अतुलप्रसादमण्डलः। स एव शिक्षकः। मम हम्म। पश्चिमबङ्गप्रदेशस्य पुरुषोत्तमपुर नगरे निवसामि। अधुना कस्मिन् नगरे? पुरुषोत्तमपुर बीरभूम मण्डलस्य पूर्वं बीरभूम मण्डलस्य। अस्तु, सम्यक्। हम्म, पुरुषोत्तमपुर नगरे निवसामि। हम्म, अधुना अहं छात्री। अहं हम्म। छात्री बी न एड् भवति संस्कृत। अधुना अहं छात्रा। अधुना अहं छात्रा। हम्म, अधुना अहं बीएड संस्कृत की सर। बीएड हाँ, शिक्षा शास्त्री। अच्छा। अधुना अहं शिक्षाशास्त्री द्वितीयवर्षे पठामि। शिक्षाशास्त्रे द्वितीयवर्षे पठामि। सम्यक्, उत्तमं। बहु सुन्दरं संस्कृतम् उक्तवती भवती। अभिनन्दनम्। इतोपि कोऽपि अस्ति वा नूतनः? नास्ति। सर्वे प्रायः पूर्वस्मिन् वर्गे आसन्, न वा? मम शब्दं शृण्वन्ति? आं महोदय। আমার শব্দ শোনা যাচ্ছে? आमां श्रूयते Sir, स्पष्टरूपेण হুম, श्रूयते। श्रूयते। उत्तमम्। सम्प्रति मम स्क्रीन् पश्यन्ति वा? आं महोदय। आम्। हा, तर्हि मम वर्गः अस्ति भाषावर्गः। अस्मिन् वर्गे वयं किं कुर्मः? किञ्चित् संस्कृतेन सम्भाषणं, संस्कृतेन वार्तालापं करिष्यामः। अस्तु वा? तेन अस्माकं किं भविष्यति? अभ्यासः भविष्यति। पूर्वस्मिन् वर्गे सः एषः सा एषा तदेतत् एतत् सर्वं वयं दृष्टवन्तः, न वा? आं महोदय। हरि ओम्। स्मरन्ति खलु? स्मरति? हरि ओम्। आमाम् इति किञ्चित्। इदानीं संस्कृते अस्ति अहं, पुनश्च किमस्ति भवान्। अहं, भवान्। यदि कश्चन पृच्छति भवन्तं भवान् कः? भवान् कः? उत्तरं किं भवितुमर्हति? यदि कश्चन चिकित्सकः अस्ति तर्हि सः वदिष्यति अहं वैद्यः, अहं वैद्यः। यदि कश्चन पृच्छति भवान् कः? यदि सः प्रोफेसर् अस्ति तर्हि सः वदिष्यति अहम् अध्यापकः, अहम् अध्यापकः। कश्चन लायर् अस्ति, यदि पृच्छति भवान् कः तर्हि किं वदिष्यति? अहं वदन्तु सर्वे। भवान् कः?
अहम् अध्यापकः। अहं अहं न्यायरक्षकः। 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 इदानीं वस्तुतस्तु भवान् इति प्रश्नः भवति पुरुषस्य कृते, महिलानां कृते प्रश्नः अन्यः भवति, प्रश्नः भिन्नः भवति। परन्तु इदानीं सर्वे, यतोहि अस्माकं वर्गः आन्लैन् माध्यमेन अस्ति, अन्तर्जालमाध्यमेन अस्ति, अतः वयं सर्वे इदानीं किं कुर्मः, आत्मानं पुरुषं পুরুষম মান্যামহে। আমরা এখন সকলে নিজেদেরকে পুরুষ মনে করব, ঠিক আছে? দে উত্তরগুলো দেব, বোঝা গেল? তর্হি অহম বৈদ্যः, অহম অধ্যাপকः, অহম न्यायरक्षकः। भवान् कः? उत्तरम् अहं अहं छात्रः। छात्रः। अहं छात्रः। प्रश्न, भवान् कः? उत्तरम् अहम् अहम् आरक्षकः। आरक्षकः। अहम् आरक्षकः। अहम् रक्षकः। आरक्षकः। पुनश्च प्रश्नः, भवान् कः? उत्तरम् अहं गायकः। अहं गायकः। भवान् कः? अहम् अभियान्त्रिकः। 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 अहं वदतु, वदन्तु सर्वे। अहम् अहम् अभियान्त्रिकः। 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 इदानीं भवान् कः? अहं नर्तकः। अहं नर्तकः। नर्तकः। अहं नर्तकः। भवान् कः? अहं कृषकः। अहं कृषकः। अहं कृषकः। भवान् कः? अहं कृषकः। कृषकः। भवान् कः? अहं तन्त्रज्ञः। अहं तन्त्रज्ञः। अहं तन्त्रज्ञः। स्पष्टम्? अवगतम्? सर्वे अवगतवन्तः वा? आम्। अवगतः। आम्। तथैव भवान् कः? अहं सैनिकः। अहं नाविकः। अहं लौहकारः। अहं गोपालकः। अहं नापीतः। अहं क्रीडकः। अहं नायकः। अस्माकं समाजे बहवः किं कुर्वन्ति? बहवः नानावृत्तेषु लग्नाः भवन्ति। सर्वेषां वृत्तिः भिन्ना भवति। कश्चन अध्यापकः भवति, कश्चन तन्त्रज्ञः भवति, कश्चन न्यायरक्षकः भवति, कश्चन आरक्षकः भवति, कश्चन सैनिकः, कश्चन नाविकः। अतः यः यस्यां वृत्तौ अस्ति सः तामेव वृत्तिं वदिष्यति। भवान् कः? यदि सः सैनिकः अस्ति तर्हि सः वदिष्यति अहं सैनिकः। यदि सः नाविकः अस्ति तर्हि सः वदिष्यति अहं नाविकः। यदि सः गोपालकः अस्ति, कौमेन् अस्ति, तर्हि सः वदिष्यति अहं गोपालकः। स्पष्टम्? स्पष्टम्। अस्तु। इदानीम् अहं भवती भवति। यदि कुत्रचित् संस्कृतं न अवगच्छति तर्हि भवन्तः मां पृच्छन्तु, अस्तु वा? सम्प्रति महिलानां कृते प्रश्नः, भवती का? भवती का? उत्तरम् अहम् अध्यापिका। अहम् अध्यापका। वयं बङ्गभाषायां वदामः आपनी के। वयं यदा कामपि महिलां पृच्छामः तदापि वदामः आपनी के। यदि पुरुषमपि पृच्छामः तदापि वदामः आपनी के। किन्तु संस्कृते भेदः अस्ति।
यदि पुरुषं पृच्छामः तदा प्रश्नः भवान् कः। यदि महिलां पृच्छामः तदा प्रश्नः भवती का। भवान् कः, भवती का। स्पष्टम्? स्पष्टम्। अस्तु, तर्हि किमस्ति? भवती का, सर्वे वदन्तु। अहम् अध्यापिका। भवती का? अहं, वदन्तु। चिकित्सकः अहं अहं वैद्या वैद्या। अहं वैद्या। अहं वैद्या। यदि चिकित्सक इति वदति तर्हि चिकित्सकः तु पुंलिङ्गे, स्त्रीलिङ्गे चिकित्सकी। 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 भवती का? अहम् अहम् आरक्षिका आरक्षिका। अहम् आरक्षिका। इदानीं भवती का? अहम् अहं पाचिका पाचिका। अहं पाचिका। भवती का? अहम् अहं न्यायरक्षिका। न्यायरक्षिका अहं न्यायरक्षिका। भवती का? अहम् স্যার পাচিকা মানেটা? পাচিকা মানে যেন রান্না করে। ঠিক গেল? अहं गायिका अहं गायिका। भवती का? भवती का? अहम् अभियांत्रिकी अहम् अभियांत्रिकी। भवती का? अहम् नर्तकी अहं नर्तकी। नर्तकी। भवती का? अहं छात्रा छात्रा। बहवः वदन्ति छात्री, परन्तु संस्कृते छात्री इति प्रयोगः प्रसिद्धः नास्ति। छात्रा इति प्रयोगः प्रसिद्धः अस्ति। अतः वयं छात्री इति न वदामः। संस्कृते किं वदामः? छात्रा इति वदामः। अस्तु, अवगच्छति? तर्हि भवती का? अहं छात्रा। भवती का? अहं वदन्तु। हरि ओम्। अहं तन्त्रज्ञा अहं तन्त्रज्ञा। इदानीं भवन्तः वदन्तु। भवती का? भोलानाथ महोदय, भवान् कः? भवान् कः? अहं गायकः। हरि ओम्। हरि ओम्। श्रूयते वा? भोलानाथ महोदय, भवान् कः? भवान् कः? आरक्षकः। आरक्षकः। सम्यक्। दीपान्विताजी, भवान् कः? क्षम्यतां दीपान्विताजी, भवती का? अहं अहं, वदतु, किमपि वदतु। भवती यत् करोति। अहम् आरक्षिका अहम् आरक्षिका। अस्तु, सम्यक्। इदानीं का अस्ति? माला महोदय, भवती का? हरि ओम्। श्रूयते वा? हरि ओम्। श्रूयते? माला महोदय अस्ति वा? वासनास् कलेक्शन् यद् आसीत्। माला महोदय, भवत्याः नाम किमस्ति? सौमी स्क्रीन् सौम्या। सौम्य महोदय। स्क्रीन् भवती का? वदतु। अहं वैद्यः
अहं वैद्या, अहं वैद्या, अहं वैद्या। आम्ही हाउस वाईफ किं भविष्यति? अहं अहं घरणी, नहीं, न, तथा नास्ति। अहं गृहिणी, अहं गृहिणी, गृहिणी। आम्ही मा किं भविष्यति? अहं अहं, শুনতে পাইনি, আরেকবার বলুন। आम्ही मा, अहं माता, अहं माता अथवा अहं जननी। अहं जननी, स्पष्टम? एवं। चित्रिता जी, भवती का? अहं नर्तकी। अहं नर्तकी। उत्तमं, सम्यक्। इदानीं संस्कृते वस्तूनां नाम। चेयर संस्कृतं किमस्ति? आसन्दः। सर्वे वदामः। कः अस्ति? आसन्दः। कः? आसन्दः। आसन्दः, कः? चषकः, चषकः, चषकः। कः? चषकः, चषकः, चषकः। कः? दन्तकूर्चः। कः? दन्तकुर्चः, दन्तकूर्चः। कः? दन्तफेनः। दन्तफेनः, कः? दन्तफेनः। दन्तफेनः, कः? स्यूतः, स्यूतः। कः? स्यूतः। स्यूतः, स्थालिका। का? स्थालिका, स्थालिका। का? उत्पीठिका, उत्पीठिका। का? उत्पीठिका, उत्पीठिका। का? छुरिका, छुरिका, छुरिका। किं? व्यजनं, व्यजनं, व्यजनं। किं? व्यजनं, व्यजनं। का? माला, माला, माला। कः? गायकः, गायकः, गायकः। कः? वृक्षः, वृक्षः। वृक्षः, कः? चमसः, चमसः, चमसः। कः? कण्डलः, कण्डलः, कण्डोलः। कण्डोलः। कः? शुकः, शुकः, शुकः। कः? शुकः। शुकः, तर्हि ब्रास् संस्कृतं किम्? द्विचक्रिका, शूद्र किं? दन्त कूर्चः। दन्तकूर्चः। टूथपेस्ट? दन्तफेनः दन्तफेनः। बाटी? वाउल? कण्डलः, कंडोल। कः? कंडोल। बैग? बैग? स्यूतः, स्यूतः। बैग स्यूतः। द्विचक्रिका। का? द्विचक्रिका। का? कपाटिका, कपाटिका। का? सिक्तवर्तिका सिक्तवर्तिका। सिक्तवर्तिका। का? अग्निपेटिका, अग्निपेटिका। अग्निपेटिका। का? वाटिका, वाटिका, वाटिका। का? वाटिका। लेखनी। का? लेखनी, लेखनी। का? लेखनी। अंकनी। का? अंकनी, अंकनी। का? अंकनी। घटी। का? घटी,
घटी। कूपी का कूपी कूपी। दरवी का दरवी दरवी। लोकयानं किम लोकयानं किम। हरि ओम। किम लोकयानं। लोकयानम् छत्रम किम। छत्रम् छत्रम कंकणम किम। किम कंकणम कंकणम पुष्पम किम। पुष्पम फेनकम किम। फेनकम फेनकम। अनन्तरं बालिका वा। एषा बालिका वा। न बालिका न। कः बालकः। कः बालकः बालकः बालकः। कः बालकः। शिक्षकः वा। एषः शिक्षकः वा। न वैद्य न कः वैद्यः न शिक्षकः न वैद्यः। कः वैद्यः वैद्यः। वैद्यः पाचकः वा। आम् पाचकः। आम् पाचकः। आम् नाम यस्। पाचकः वा। आम् पाचकः। दूरवाणी वा। हरि ओम। नः आम् आम दूरवाणी आम् दूरवाणी वा। दूरवाणी आम् दूरवाणी। दूरवाणी आम् दूरवाणी। एकं क्षणं किञ्चित् अपेक्षां करोतु। हरि ओम। श्रूयते वा। आम् तर्हि आम् न वा। विद्यालयः वा। हरि ओम। विद्यालयः वा। न न विद्यालय विद्- गृह विद्यालयः न विद्यालयः आम् न विद्यालयः। आम् विद्यालय विद्यालय अस्ति खलु। यदा विद्यालयः चेत् हाँ तर्हि विद्यालयः एषः विद्यालयः वा। आम् विद्यालयः। आम् विद्यालयः एषः चषकः वा। न न चषकः दशकः न न कूपी एषः कूपी एषा कूपी। एषा कूपी। एषा कूपी एषा कूपी। घटी वा। आम् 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 घटी एषा घटी एषा घटी। एषा घटी। शीतकं वा।
शीतकं वा? हरि ओम्। आम् शीतकं वा शीतकं, शीतकं नाम फ्रिज्। फ्रिज् संस्कृतं शीतकं। विहगः वा? आम् आम्। गौः वा? न न। कः? अश्वः अश्वः अश्वः। अश्वः। उत्तः एषः रामकृष्णः वा? न न न एषः विवेकानन्दः एषः विवेकानन्दः। एषः विवेकानन्दः। एषः नर्तकः वा? आम् न न न एषः एषा नर्तकी नर्तकी एषा नर्तकी। एषा नर्तकी। एषः चषकः वा? आम् एषः चषकः आम् एषः चषकः। स्पष्टम् अवगच्छति? आम् आम् एषा छुरिका वा? आम् आम् एषा छुरिका आम् एषा छुरिका। एषा छुरिका। अवगच्छति? आम् आम् वृक्षः अस्ति। कः अस्ति? वृक्षः वृक्षः अस्ति वृक्षः अस्ति किन्तु फलं नास्ति। नास्ति फलं नास्ति। वृक्षः अस्ति, फलं नास्ति। चषकः अस्ति। कः अस्ति? कः चषकः अस्ति? चषकः अस्ति किन्तु जलं अस्ति नास्ति। चषकः अस्ति, जलं नास्ति। वृष्टिः अस्ति। वृष्टिः अस्ति किन्तु छात्रं नास्ति छात्रं नास्ति। छात्रं नास्ति। तर्हि अस्ति नास्ति। अस्ति नास्ति। अस्ति नास्ति योगे सर्वे एकमेकं वाक्यं वदन्तु। हरि ओम्। अस्ति नास्ति। अत्र विद्यालयः अस्ति छात्रः नास्ति सम्यक्। इतोपि विद्यालयः अस्ति, छात्रः नास्ति। इतोपि वदतु। जलाशयः अस्ति नास्ति जलाशयः अस्ति, मत्स्यः नास्ति। आम्। इतोपि वाटिका अस्ति वृक्षः वा पुष्पः नास्ति वाटिका अस्ति, पुष्पं नास्ति। पुष्पं नास्ति अस्तु, सम्यक्, उत्तमम्। इतोपि वदन्तु। नगरम् अस्ति वृक्षः नास्ति नगरमस्ति, वृक्षः नास्ति। सम्यक्। इतोपि चिकित्सालयः अस्ति वैद्यः नास्ति वैद्यः नास्ति। चिकित्सालयः अस्ति, वैद्यः नास्ति। सम्यक्। इतोपि स्यूतः अस्ति पुस्तकं नास्ति स्यूतः अस्ति, पुस्तकं नास्ति।
उत्तमम्। इदानीं संस्कृते एकं प्रसिद्धम् अव्ययमस्ति कुत्र। किमस्ति? कुत्र। वृक्षः कुत्र अस्ति? वृक्षः तत्र अस्ति। वृक्षः कुत्र अस्ति? तत्र अस्ति। वृक्षः तत्र अस्ति। वृक्षः कुत्र अस्ति? वृक्षः तत्र अस्ति। तत्र अस्ति। युवकः कुत्र अस्ति? युवकः अत्र अस्ति। युवकः कुत्र अस्ति? युवकः अत्र अस्ति। युवकः अत्र अस्ति। तर्हि तत्र अत्र तत्र अत्र अक्षरधाम अक्षरधाम कुत्र अस्ति? अक्षरधाम अन्यत्र अस्ति। अर्थात् अत्र नास्ति, तत्र नास्ति, अन्यत्र अस्ति। अर्थात् मम दृग्गोचरं न भवति। मम अहम् इदानीं सम्प्रति अत्रापि अक्षरं न पश्यामि, तत्रापि अक्षरं न पश्यामि। तर्हि अक्षरधाम कुत्र अस्ति? अन्यत्र अस्ति। सम्प्रति देहल्याम् अस्ति न वा? डेल्ली नगरे अस्ति। अतः अक्षरधाम कुत्र अस्ति? अक्षरधाम अन्यत्र अस्ति। देवः कुत्र अस्ति? देवः सर्वत्र अस्ति। वायुः कुत्र अस्ति? वायुः कुत्र अस्ति? वायु सर्वत्र अस्ति। सर्वत्र अस्ति। तर्हि अत्र तत्र अन्यत्र सर्वत्र प्रश्नः कुत्र? तर्हि भवन्तः अत्र तत्र सर्वत्र अन्यत्र योगे वाक्यानि वदन्तु। हरि ओम्। श्रूयते वा? वदन्तु। कानिचन वाक्यानि वदन्तु। वदन्तु। माता कुत्र अस्ति? माता अत्र अस्ति। भ्राता कुत्र अस्ति? भ्राता तत्र अस्ति। भ्राता तत्र अस्ति। वनं कुत्र अस्ति? वनं अन्यत्र अस्ति। वनम् अन्यत्र अस्ति। बाटिका कुत्र अस्ति? बाटिका सर्वत्र अस्ति। वाटिका सर्वत्र अस्ति। सम्यक् सम्यक्। विद्यालयः कुत्र अस्ति? विद्यालयः सर्वत्र अस्ति। सर्वत्र ग्रामे नगरे सर्वत्र किमस्ति? विद्यालयः अस्ति। शिक्षकः कुत्र अस्ति? शिक्षकः सर्वत्र अस्ति। एवं सर्वे वदन्तु कानिचन वाक्यानि। हरि ओम्। रामः कुत्र अस्ति? रामः तत्र अस्ति। श्यामः कुत्र अस्ति? श्यामः अत्र अस्ति। वैद्यः कुत्र अस्ति? वैद्यः सर्वत्र अस्ति। इतोपि बालकः कुत्र अस्ति? बालकः तत्र अस्ति। देवः कुत्र अस्ति? ईश्वरः कुत्र अस्ति? ईश्वरः सर्वत्र अस्ति। वृन्दावनधाम कुत्र अस्ति? वृन्दावनधाम तत्र अस्ति। सम्यक् उत्तमं। सौमीजी भवती अपि वदतु। देवः कुत्र अस्ति? देवः सर्वत्र अस्ति। একটাই ছবি দেখাচ্ছে এখানে। ছবি তো একটাই আছে, কিন্তু নিজের থেকে বলতে হবে কিছু কিছু।
अत्र तत्र रामः এখানে সেখানে অন্য জায়গায় সব জায়গায় रामः कुत्र अस्ति रामः अ, इत्र अस्ति अत्र अस्ति अत्र अत्र अस्ति हम्म छात्रः कुत्र अस्ति छात्रः अन्यत्र अस्ति तत्र अस्ति तत्र तत्र अस्ति शिक्षकः इतोपि कुत्र अस्ति शिक्षकः अन्यत्र अस्ति शिक्षकः अन्यत्र अस्ति सम्यक् वासयानं कुत्र अस्ति वासयानं सर्वत्र अस्ति आम् वासयानं लोकयानं सर्वत्र अस्ति वृक्षः कुत्र अस्ति वृक्षः अत्र अस्ति अथवा वृक्षः सर्वत्र अस्ति न वा सर्वत्र अस्ति सर्वत्र अस्ति सः वैद्यः कः वैद्यः सः वैद्यः सः वैद्यः तस्य नाम राजेशः सः वैद्यः तस्य नाम राजेशः सः शिक्षकः तस्य नाम प्रभाकरः सः छात्रः तस्य नाम किशोरः तर्हि सः तस्य अवगच्छति आम् आम् तर्हि सः तस्य एषः देवः कः देवः एषः देवः एषः देवः एषः देवः एतस्य नाम कृष्णः कस्य नाम कृष्णः एतस्य नाम नाम कृष्णः एतस्य नाम कृष्णः एतस्य नाम कृष्णः एषः विज्ञानी कः विज्ञानी एषः विज्ञानी एषः विज्ञानी एतस्य नाम अब्दुल कलामः कस्य नाम अब्दुल कलामः एतस्य नाम एतस्य नाम अब्दुल कलामः तर्हि एषः एतस्य सः तस्य सः तस्य অর্থাৎ আমাদের যদি কেউ কাছাকাছি থাকে তাহলে আমি যদি বলি এনার নাম তাহলে এনার নাম কি বলবো এ তাস্য নাম যদি কেউ দূরে থাকে তাহলে সেক্ষেত্রে বলবো কি বলবো তাস্য নাম কি বলবো উনার নাম তাহলে কি বলবো তাস্য নাম বোঝা গেল अवगच्छति आम् महोदय एषः देशभक्तः कः देशभक्तः एषः देशभक्तः एषः देशभक्तः एतस्य नाम भगतसिंहः कस्य नाम भगतसिंहः एतस्य नाम भगतसिंहः एतस्य नाम भगतसिंहः तर्हि एषः एतस्य एषः एतस्य नाम भगतसिंहः अनन्तरं सः तस्य सः तस्य एषः एतस्य कस्य नाम नारायणः कस्य नाम नारायणः एतस्य नाम नारायणः
नारायणः एतस्य नाम नारायणः कस्य नाम सौरभः एतस्य नाम हम्म सौरभः सौरभः इदानीम् अहं यद् वदामि एषः क्रीडकः अग्रे वदन्तु एर नाम विराट তাহলে কি হবে एषः क्रीडकः হুম कश्- হুম एतस्य नाम विराट एतस्य कोहली कोहलिः हाँ एतस्य नाम विराट कोहली हम्म इदानीं कः अस्ति एषः देशभक्तः एतस्य नाम हम्म सावरकरः हाँ एतस्य नाम विनायक दामोदर सावर्करः विनायक दामोदर सावर्करः सावरकरः तर्हि एषः देशभक्तः एतस्य नाम सावर्करः अनन्तरं एषः क्रीडकः एतस्य नाम ईशानः एतस्य नाम ईशानः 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 इदानीम् एषः क्रीडकः एतस्य नाम रोहितः एतस्य नाम रोहितः रोहितः एषः ग्रन्थः एतस्य नाम चरकसंहिता एतस्य चरकसंहिता नाम चरकसंहिता स्पष्टम् अवगतवन्तः आम्। आम् अस्तु तम् सा वैद्या का वैद्या सा वैद्या सा वैद्या तस्याः नाम रमा कस्याः नाम रमा तस्याः नाम रमा तस्याः नाम रमा तर्हि सा तस्याः सा शिक्षिका का शिक्षिका सा शिक्षिका सा शिक्षिका तस्याः नाम प्रभा तस्याः नाम प्रभा सा छात्रा सा छात्रा तस्याः नाम सुमा तर्हि सा तस्याः तस्याः सः तस्याः सः की है सः तस्य तस्य सः तस्य सा तस्याः तस्याः एषः एषः एतस्य एषः एतस्य एषः एषः एतस्य एषः एतस्य अवगच्छति आम् महोदय एषः एतस्य एषा तपस्विनी का तपस्विनी एषा तपस्विनी एषा तपस्विनी एषा तपस्विनी एतस्याः नाम शारदा कस्याः नाम शारदा कस्याः नाम शारदा एतस्याः नाम एतस्याः शारदा एतस्याः नाम यत्र स्पेलिंग् मिस्टेक् अस्ति सा इति भविष्यति दन्तस एषा गायिका का गायिका एषा गायिका एषा गायिका एतस्याः नाम
सुब्बलक्ष्मीः कस्याः नाम सुब्बलक्ष्मीः कस्याः एतस्याः नाम नाम सुब्बलक्ष्मीः शुभलक्ष्मी एतस्याः नाम शुभलक्ष्मी एतस्या नाम शुभलक्ष्मीः एतस्याः नाम सुब्बलक्ष्मीः एषा गणितज्ञा का नाम गणितज्ञा एषा एषा गणितज्ञा गणितज्ञा एषा गणितज्ञा एतस्याः नाम शकुन्तला देवी देवी कस्याः नाम शकुन्तला देवी एतस्याः नाम एतस्याः शकुन्तला शकुन्तला देवी एतस्याः नाम शकुन्तला देवी एषा देशभक्ता एषा देशभक्ता एतस्याः नाम किम् हरि ओम् लक्ष्मीबाई झांसी लक्ष्मीबाई एतस्याः नाम लक्ष्मीबाई एषा देवी एषा देवी एतस्याः अनन्तरं किं नाम भविष्यति दुर्गा एतस्याः नाम दुर्गा उत्तमम् एषा महाकाशचारिणी अनन्तरं एतस्याः नाम किम् एतस्य नाम एतस्याः कल्पना नाम कल्पना एतस्याः नाम कल्पना एतस्य नाम कल्पना एतस्याः नाम कल्पना एषा एषा सुषमा स्वराज एतस्याः नाम सुषमा स्वराजः स्पष्टम् স্যার একটা প্রশ্ন ছিল आं पृच्छतु যখন আমরা সা বলছি তখন আমরা বলছি যে সা শিক্ষিকা তখন বলছি যে তস্যা শিক্ষিকা তখন তো বিসর্গ হচ্ছে না ওখানে तस्याः তস্যাহাই হবে तस्य तस्या মানে আমরা বাংলাতে বলি সে তাই তো হ্যাঁ তারপরে আবার বলি তার ধরুন সে গায়িকা তার নাম ধরুন তার নাম হলো শ্রেয়া ঘোষাল তাই তো সে গায়িকা তার নাম শ্রেয়া ঘোষাল ঠিক আছে আবার আমি যখন পুরুষকে বলছি সে গায়ক তার নাম অরিজিৎ বা কিছু তাহলে সেক্ষেত্রে আমি কি করি সে পুংলিঙ্গ সে বলছি স্ত্রীলিঙ্গ সে বলছি কিন্তু সংস্কৃত বলছে না পুংলিঙ্গ বললে আমি বলবো সহ আর স্ত্রীলিঙ্গ হলে আমি বলবো সা বোঝা গেল হ্যাঁ স্যার সেটা ঠিক আছে তস্যার আমি বলতে চাইছি প্রতিটা ক্ষেত্রে তাহলে বিসর্গটা থাকবে পুংলিঙ্গকে বলবো তস্য তস্য তার পুংলিঙ্গে তস্য সেখানে বিসর্গ থাকবে না আচ্ছা স্ত্রীলিঙ্গে কি হবে তস্যাহ স্ত্রীলিঙ্গে তস্যাহ সেখানে বিসর্গ থাকবে আচ্ছা ওটাই জিজ্ঞেস করছিলাম বোঝা গেল হ্যাঁ तर्हि एतस्याः नाम शारदा एतस्याः नाम शारदा एतस्याः नाम
शकुन्तला देवी एतस्याः नाम किम्? शकुन्तला देवी। एतस्याः नाम शकुन्तला देवी। शकुन्तला देवी, शकुन्तला देवी। एतस्याः नाम एतस्याः नाम ऐश्वर्या राय। हाँ, एतस्याः नाम ऐश्वर्या। इदानीं तर्हि सा तस्याः, सा तस्याः, एषा एतस्याः, सः सः तस्य तस्य सः तस्य, सः तस्य तस्य, एषः एतस्य एतस्य एतस्य, एषा एतस्य एषा एतस्याः, एषा एतस्याः। एतस्याः। स्पष्टम्? मम लेखनी, मम अमर, मम लेखनी कस्य लेखनी? मम लेखनी मम लेखनी। मम दूरवाणी कस्य दूरवाणी? कस्य दूरवाणी? हरि ओम। मम दूरवाणी मम दूरवाणी। তাহলে মম মানে হচ্ছে আমার, পুংলিঙ্গ স্ত্রীলিঙ্গ সর্বত্রই কি হয়? আমার এই অর্থে কি প্রয়োগ হয়? মম। কি প্রয়োগ হয়? মম। मम संगणकम कस्य संगणकम? मम सङ्गणकम्। मम संगणकम। मम गृहं कस्य गृहं? कस्य गृहं? मम गृहं मम गृहं, मम गृहं। मम यानं कस्य यानं? कस्य यानं? मम जानम यानं मम यानं। मम कार्यालयः कस्य कार्यालयः? मम मम कार्यालयः कार्यालयः मम कार्यालयः। मम ग्रामः कस्य ग्रामः? मम ग्रामः मम ग्रामः। मम देशः कस्य देशः? मम देशः मम देशः, मम देशः। स्पष्टम्? आम्। आम् तर्हि मम अनन्तरं भवतः भवत्याः, भवतः वयं आदौ पठितवन्तः। भवतः नाम किं? भवत्याः नाम किं? पठितवन्तः न वा? हरि ओम, श्रूयते? हरि ओम। आम् महोदय श्रूयते। आं महोदय। तर्हि मम भवतः भवत्याः, भवतः भवत्याः। मम नाम भवतः नाम भवत्याः नाम। मम माता भवतः माता भवत्याः माता। আমার মা আপনার মা আপনার মা। পুংলিঙ্গে ভবতः মাতা, স্ত্রীলিঙ্গে ভবত্যাः মাতা। বোঝা গেছে? স্পষ্টম? आम् हाँ, যেমন मम गृहं भवतः गृहं भवत्याः गृहं। मम अनुजः भवतः अनुजः भवत्याः अनुजः। स्पष्टम्? इदानीं
दशरथस्य पुत्रः रामः। कस्य पुत्रः रामः? दशरथस्य पुत्रः रामः। दशरथस्य पुत्रः रामः। दशरथस्य पुत्रः रामः। शिवस्य पुत्रः गणेशः। कस्य पुत्रः गणेशः? शिवस्य पुत्रः गणेशः। शिवस्य पुत्रः गणेशः। कस्य पुत्रः अर्जुनः? पाण्डुराजः पुत्रः अर्जुनः। पाण्डुराजस्य पुत्रः अर्जुनः। पाण्डुराजस्य पुत्रः अर्जुनः। कस्य पुत्रः कृष्णः? वसुदेवस्य पुत्रः कृष्णः। वसुदेवस्य पुत्रः कृष्णः। वसुदेवस्य पुत्रः कृष्णः। वसुदेवः वसुदेवस्य। वसुदेवस्य पुत्रः कृष्णः। कस्य पुत्रः अशोकः? कस्य पुत्रः अशोकः? हरि ओम्। दशरथस्य पुत्रः बिन्दुसारस्य पुत्रः अशोकः। बिन्दुसारस्य पुत्रः अशोकः। कस्य पुत्रः अक्षः? रावणस्य पुत्रः अक्षः। रावणस्य पुत्रः अक्षः। तर्हि दशरथः दशरथस्य। रामः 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 किं भवति? रामस्य। रामस्य। शिवः शिवः शिवस्य। शिवः शिवस्य। शिवः शिवस्य। देवः देवस्य। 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 देवः देवस्य। देवः देवस्य। अध्यापकः अध्यापकस्य। अध्यापकः अध्यापकस्य। गायकः गायकस्य। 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 पाचकः पाचकस्य। शुकः शुकस्य। शुकस्य। रामस्य पिता दशरथः। कस्य पिता दशरथः? रामस्य। रामस्य पिता रामस्य पिता दशरथः। रामस्य पिता दशरथः। कस्य पिता शिवः? गणेशस्य पिता शिवः। गणेशस्य पिता शिवः। कस्य पिता रावणः? अक्षस्य पिता रावणः। अक्षस्य पिता रावणः। कस्य पिता बिन्दुसारः? अशोकस्य पिता बिन्दुसारः। अशोकस्य पिता बिन्दुसारः। अशोकस्य पिता बिन्दुसारः। स्पष्टम्? कस्य शिष्यः कर्णः? परशुरामस्य कर्णः। परशुरामस्य शिष्यः रामः। परशुरामस्य शिष्यः रामः। कस्य शिष्यः एकलव्यः? द्रोणाचार्यस्य शिष्यः एकलव्यः। द्रोणाचार्यस्य शिष्यः एकलव्यः। द्रोणाचार्यस्य शिष्यः एकलव्यः। कस्य शिष्यः विवेकानन्दः?
रामकृष्णस्य शिष्यः विवेकानन्दः रामकृष्णस्य शिष्यः विवेकानन्दः। कस्य शिष्यः रामः? वसिष्ठस्य शिष्यः रामः। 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 कर्णस्य गुरुः परशुरामः। कस्य गुरुः परशुरामः? कर्णस्य गुरुः परशुरामः। गुरुः परशुरामः। परशुरामः। कस्य गुरुः वसिष्ठः? रामस्य रामस्य गुरुः गुरुः वसिष्ठः। रामस्य गुरुः वसिष्ठः। रामस्य गुरुः वसिष्ठः। कस्य गुरुः आदिशङ्करः? पद्मपादस्य गुरुः पद्मपादस्य गुरुः पद्मपादस्य गुरुः आदिशङ्करः आदिशङ्करः। कस्य गुरुः बलरामः? दुर्योधनस्य गुरुः बलरामः दुर्योधनस्य गुरुः परशुरामः। दुर्योधनस्य गुरुः परशुरामः। सम्यक्। कस्य पत्नी कौसल्या? दशरथस्य पत्नी कौसल्या। दशरथस्य पत्नी कौशल्या हाँ, दशरथस्य पत्नी कौसल्या। दशरथस्य पत्नी कौसल्या। कस्य पत्नी उमा? शिवस्य पत्नी उमा। शिवस्य पत्नी उमा। कस्य पत्नी सुभद्रा? कस्य पत्नी सुभद्रा? हरि ओम। अर्जुनस्य पत्नी सुभद्रा। अर्जुनस्य पत्नी सुभद्रा। कस्य पत्नी मंदोदरी? रावणस्य पत्नी रावणस्य मंदोदरी। पत्नी रावणस्य पत्नी मंदोदरी। रावणस्य पत्नी मंदोदरी। इदानीं कौसल्यायाः पतिः दशरथः। कौसल्यायाः पतिः दशरथः। कस्याः पतिः दशरथः? कस्याः पतिः दशरथः वदन्तु? कौसल्याः पतिः कौसल्यायाः। कौसल्यायाः कस्याः? कौसल्यायाः। पश्यन्ति? स्क्रीन् पश्यन्ति वा? कौसल्या षष्ठ्यां कौसल्यायाः। कौसल्यायाः। कौसल्या किं भवति? कौसल्याः। कौसल्यायाः। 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 रमायाः। रामायाः। सीतायाः। अनन्तरं पाचिकायाः।
अनन्तरम् एकं भवति नदी किं भवति नद्याः नदी नदी नद्याः भगिनी भगिन्याः भगिनी किं भविष्यति भगिनी भगिन्याः नदी नद्याः अवगच्छति आं महोदय तर्हि कौसल्यायाः पतिः दशरथः कस्याः पतिः शिवः उमायाः पतिः शिवः उमायाः पतिः शिवः उमायाः पतिः शिवः कस्याः कस्याः पतिः अर्जुनः हरि ओम् सुभद्रायाः पतिः अर्जुनः सुभद्रायाः पतिः अर्जुन सुभद्रायाः पतिः अर्जुनः तर्हि कुन्त्याः पतिः पाण्डुराजः कस्याः पतिः पाण्डुराजः कुन्त्याः पतिः पाण्डुराजः कुन्त्याः पतिः पाण्डुराजः तर्हि कुन्त्याः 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 अरुन्धत्याः पतिः वसिष्ठः कस्याः पतिः वसिष्ठः कस्याः पतिः वसिष्ठः अरुन्धतिः पतिः वसिष्ठः अरुन्धत्याः अरुन्धत्याः पतिः नदी नदी नद्याः अरुन्धती अरुन्धती अरुन्धत्याः अरुन्धति अरुन्धत्याः जननी जनन्याः जनन्याः देवी देव्याः देव्याः भगिनी भगिन्याः जननी जनन्याः जनन्याः अध्यापिका अध्यापिका अध्यापिकाः अध्यापिकायाः अध्यापिकायाः देवी देव्याः अध्यापिका अध्यापिकायाः गायिका गायिकायाः गायिकायाः छुरिका छुरिका छुरिकायाः छुरिकायाः ग्रन्थः ग्रन्थः ग्रन्थस्य ग्रन्थः ग्रन्थस्य वृक्षः वृक्षस्य वृक्षः वृक्षस्य वृक्षस्य वाटिका वाटिकायाः दूरवाणी दूरवाण्याः कूपी कूप्याः अवगच्छन्ति आं महोदय कस्याः पुत्रः भीष्मः
कस्याः पुत्रः भीष्मः? गंगा गंगस्य पुत्र हा? गंगायाः कस्य? गंगायाः पुत्रः भीष्मः भीष्मः। कस्याः पुत्रः लक्ष्मणः? सुमित्रायाः पुत्रः लक्ष्मणः सुमित्रायाः पुत्रः लक्ष्मणः। सुमित्रायाः पुत्रः लक्ष्मणः। कस्याः पुत्रः कृष्णः? कस्याः पुत्रः कृष्णः? देवक्याः पुत्रः कृष्णः देवक्याः पुत्रः कृष्णः। कस्याः पुत्रः गणेशः? पार्वत्याः पुत्रः गणेशः पार्वत्याः पुत्रः गणेशः। कस्य कस्य माता कुन्ती? कर्णस्य माता कुन्ती भरतः माता कैकेयी। परिवर्तनं करोतु। भरतः माता कैकेयी। भरतस्य माता कैकेयी। भरतस्य माता कैकेयी। अर्णव महोदय अस्ति वा? अर्णव महोदय दीपान्विताजी अस्ति वा? স্যার আমি শুনতে পাইনি, আরেকবার বলবেন? भवती वदतु। गणेशः माता पार्वती। परिवर्तनम्। पार्वत्याः पुत्रः गणेशः। पार्वत्याः पुत्रः गणेशः। कस्य माता पार्वती? गणेशस्य माता पार्वती। गणेशस्य माता पार्वती। उत्तमम्। सोमी जी, कस्य माता कुन्ती? कर्णस्य माता कुन्ती। कर्णस्य माता कुन्ती। एवं सर्वे षष्ठी विभक्तिम् उपयुज्य एकमेकं वाक्यं वदन्तु। झटिति वदन्तु। हरि ओम्। श्रूयते वा? रामस्य पुस्तकं रमायाः पुस्तकं। रामायणः पुस्तकम् अस्ति। अस्तु। हरि ओम्। न श्रूयते वा? हरि ओम्। हाँ सर, हरि ओम्। रामस्य श्रूयते खलु? पुस्तकम् अस्ति। अस्तु। हेलो, श्रूयते, वदतु। रामस्य पुस्तकम् अस्ति। रमायाः पुस्तकम् अस्ति। শোনা যাচ্ছে স্যার? কিভাবে? সংস্কৃতে শৃণোति वा अथवा श्रूयते वा? स्पष्टम्? अस्तु। तो वदन्तु सर्वे। सर्वैः वक्तव्यमस्ति। रामस्य पुत्रः लवः। सीतायाः पुत्रः लवः। सम्यक्। रामस्य पुत्रः लवः, सीतायाः पुत्रः लवः। उत्तमम्।
इतोपि अहमेकं वदामि। रामकृष्णस्य शिष्यः विवेकानन्दः, शारदायाः शिष्यः विवेकानन्दः। भवन्तः वदन्तु इतोपि। এখন দেখুন, ইদানিম সর্বে স্বপরিচয়ম সংস্কৃতেন করিষ্যন্তি। প্রত্যেকের বাড়িতে কে কে আছেন? বাবা থাকলে মম জনকস্য নাম, মা জননী জনন্যাহ নাম, যেমন নদী নদ্যাহ জননী জনন্যাহ। গ্রাম মম গ্রামস্য নাম, মম গ্রামস্য নাম হয়ে গেল। অথবা বাড়ি আমাদের পরিবারের সবার যদি পরিচয় করাই, মম জনকস্য নাম, মম জনন্যাহ নাম, মম আমার বড় দাদা থাকলে মম অগ্রজস্য নাম, ছোট ভাই থাকলে মম অনুজস্য নাম। বোঝা গেল? মম অগ্রজস্য নাম, মম অনুজস্য নাম। যদি বড় দিদি থাকে তাহলে কি হবে? বড় দিদিকে সংস্কৃতে কি বলা হয়? কিম বদামহ? বড় দিদি অগ্রজা। তাহলে আমার বড় দিদির নাম কিম ভবিষ্যতি সংস্কৃতে? मम अग्रजायाः। মম অগ্রজায়াহ নাম। আমার ছোট বোনের নাম তাহলে কি হবে? মম ভগিন্যাহ নাম অথবা মম অনুজায়াহ নাম। বোঝা গেল? হরি ওম। শ্রূয়তে? श्रूयते। तर्हि सर्वे सर्वे संस्कृतेन स्वपरिचयं कर्तुं शक्नुवन्ति वा? आम् महोदय। आम महोदय। আমার গ্রামের নাম হলে মম গ্রামস্য নাম। আমার দেশের নাম কি হবে? देशस्य। মম দেশস্য নাম। আমার রাজ্যের নাম কি হবে? मण्डलस्य। মণ্ডলস্য। মম না, রাজ্যের নাম মম রাজ্যস্য নাম, মম রাজ্যস্য নাম। পশ্চিমবঙ্গম মম রাজ্যস্য নাম। আমার জেলার নাম কি হবে? জেলাটা মণ্ডল হয় না স্যার? হ্যাঁ, মণ্ডল। तर्हि मम मण्डलस्य नाम अथवा मम जिलायाः नाम, जिला मम जिलायाः नाम। अवगच्छति? सर्वे वक्तुं शक्नुवन्ति? आम्। আমার দাদুর নাম তাহলে কি হবে? পিতামহস্য। হ্যাঁ, মম পিতামহস্য নাম। আর ঠাকুমার নাম হলে? ঠাকুমার নাম কি হবে? मातामहस्य नामः। হ্যাঁ, ঠাকুমাকে পিতামহী বলা হয়। আর মামা বাড়ির মামা দিদাকে বলা হয় কিম বদামহ? मातामह। মাতামহী। মাতামহ মাতামহী। মামা দাদু হচ্ছে মাতামহ আর কি বলে? মাতামহী। অবগচ্ছতি? এত তাড়াতাড়ি বললেন সব লিখতে পারিনি। বোঝা যাচ্ছে না? বোঝাতে গেছে, কিছু কিছু লেখার ছিল, লেখা যায় না। কোনটা বুঝতে পারেননি বলুন? ওই মামার বাড়ির দাদু দিদার নাম। মামার বাড়ির মামা দাদুকে বলা হয় মাতামহ, যেহেতু ওটা মায়ের দিক থেকে তাই মাতামহ মাতামহী। বাবার দিক থেকে পিতামহ পিতামহী। বোঝা গেল? হ্যাঁ স্যার। উড়িয়াতে পিতামহকে কি বলে জানো? উড়িয়াতে পিতামহকে বলে জেজে বাবা, জেজে বাবা।
জেজে বাপ্পা। আর ঠাকুমাকে বলে জেজেমা। আর মামার ঘরে মামা দাদুকে বলে অজা। আর মামা দিদাকে বলে আই। বোঝা গেল? উড়িয়াতে হ্যাঁ স্যার। ওড়িশাতে দাদা মানে কি জানেন? দাদা দাদা মানে কি বলুন তো? দাদা মানে হচ্ছে গিয়ে কাকু। দাদা মানে কাকু আর ভাই মানে দাদা। আর ছোট ভাইকে বলা হয় সান্ন ভাই। বুঝুଛନ୍ତି আপনারা মানে? বুঝতে পারছেন? হ্যালো? হ্যাঁ বুঝেছি। হ্যাঁ স্যার। কেউ ঘুমিয়ে যাচ্ছেন না তো? ক্লাসটা তো এখন ঠিক আছে, কিন্তু আপনাদের এমন সময় ক্লাস, এরপরে শীতকাল আসবে ধীরে ধীরে, নয়? আপনাদের সেশনটা ডিসেম্বরে শেষ হবে মনে হচ্ছে। ডিসেম্বর জানুয়ারির দিকে শেষ হবে না? ধরুন অক্টোবরে শুরু হলো, নভেম্বর, ডিসেম্বর জানুয়ারি হয়ে যাবে, তাই তো? হ্যাঁ স্যার। শীতকালে সবাই ঘুমিয়ে যাবে। বোঝা যাচ্ছে? হ্যাঁ স্যার বুঝে যাচ্ছি। বেশ। আপনারা কেউ ওড়িয়া জানেন? ওড়িয়া? ওড়িশা এসছেন ঘুরতে কেউ? না স্যার। আসেননি? পুরী এসছেন? পুরী কেউ আসেননি? হ্যাঁ স্যার, পুরী তো গেছি, কিন্তু ওড়িয়া জানি না। শুধু ওই একটা ধাই কিরি কিরি বলে ওরা খুব বলে, ওইটা শুনেছিলাম তখন। ওটা ওটা একটু মানে তাড়াহুড়ো করার অর্থে আর কি, মানে ওটা ব্যবহৃত হয় এখানে, ওই এটা। উড়িষ্যাতে তো, পুরীতে তো পুরো বাঙালিতে ভর্তি। ওখানে অনেক দোকান পত্র, সবই বাঙালি আছে অনেকে। স্যার আপনার বাড়ি উড়িষ্যাতে? না না, আমার বাড়ি উড়িষ্যা নয়, আমার বাড়ি মেদিনীপুর, দীঘার কাছে। আমি থাকি এখন উড়িষ্যাতে, চাকরি করি আর কি। হুম। জন্ম মেদিনীপুরে, পড়াশোনা বেলুড়ে, চাকরি এখন করছি উড়িষ্যাতে। ইদানিং কিম কিম আবশ্যকম। হ্যাঁ বলুন। ইউনিভার্সিটিতে হ্যাঁ হ্যাঁ, কি বলছেন? শোনা যাচ্ছে না। আপনি চাকরি কোথায়? উড়িষ্যার কোনো ইউনিভার্সিটিতে? না। হ্যাঁ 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 হ্যাঁ, আমি এখানেও সংস্কৃত ভাষা শেখাই। দুটো, মানে এখানে আয়ুর্বেদিক মেডিকেল কলেজ আছে একটি, ওখানে সংস্কৃত আমি, মানে আমাদের সেন্ট্রাল সংস্কৃত ইউনিভার্সিটি নিউ দিল্লি আছে, ওনারা একটা প্রজেক্টে কাজ করেন, সেটি হচ্ছে গিয়ে সেন্টার ফর সংস্কৃত লার্নিং। মানে আমাদের বিভিন্ন ইউনিভার্সিটিতে, আয়ুর্বেদিক ইনস্টিটিউশনে, আইআইটিতে, আইআইএম এ, এই সমস্ত জায়গায় সংস্কৃত সেন্টার করা হয়। সেখানে অনেকজন সংস্কৃত আগ্রহী থাকে, কারণ আইআইটি ইত্যাদিতে আইকিএস একটা থাকে, ইন্ডিয়ান নলেজ সিস্টেম, যেখানে হিউম্যানিটিস বলে একটি সাবজেক্ট আছে, যেখানে অনেকেই সংস্কৃত পড়তে চায়, শিখতে চায়। তাই ওই সমস্ত জায়গায় সংস্কৃত শেখানো হয় সেন্ট্রাল সংস্কৃত ইউনিভার্সিটির দ্বারা। তো ওইরূপই একটি সেন্টার এখন উড়িষ্যাতে আছে। আপনারা নাম শুনে থাকবেন হয়তো, উড়িষ্যায় একটি ইউনিভার্সিটি আছে, শ্রী শ্রী ইউনিভার্সিটি। শ্রী শ্রী ইউনিভার্সিটিতে আছি আমি এখন। বেশ, तर्हि किं किम् आवश्यकं, किं किम् आवश्यकम् अस्माकं जीवने, किं किम् आवश्यकं? सुखं, सुखम् आवश्यकं, धनं, धनम् आवश्यकं, आम् आवश्यकम्। आम्। धनम् आवश्यकम्।
आरोग्यम आरोग्यम न आवश्यकम। आरोग्य जलम जलम आवश्यकम् आवश्यकम। जलम आवश्यकम। गृहम आवश्यकम् पठनम आवश्यकम् ज्ञानम आवश्यकम् भोजनम आवश्यकम् भ्रमणम आवश्यकम् भ्रमणम आवश्यकम आम् आवश्यकम। आम् औषधम मास्तु औषधम मास्तु मास्तु। दुःखम मास्तु मास्तु। कष्टम मास्तु मास्तु। कोपः मास्तु मास्तु। विघ्नं मास्तु मास्तु विघ्नं मास्तु। तरी मास्तु आवश्यकम অর্থাৎ আমার কিছু প্রয়োজন হলে তাহলে কি বলবো আবশ্যকম। লবণ খেতে বসছেন লবণের দরকার তাহলে কি লবণম আবশ্যকম লবণম আবশ্যকম। জল দরকার জলম আবশ্যকম। কেউ যদি বলে ভাত দেবো প্রয়োজন না থাকলে কি বলবো মাস্তু কিম মাস্তু। অবগচ্ছতি? आम् সংস্কৃতে মা কথার অর্থ কিন্তু না। মা কথার অর্থ কি ना না। না। সংস্কৃতে মা কথার অর্থ না। বাংলায় মা মানে জননী, তাই তো? আর ওড়িশাতে মা বলতে সাধারণত ঠাকুমাকে বোঝায়, মানে জেজেমা, কিন্তু জেজেমাকে অনেকে মা মা বলে ডাকে। নিজের মাকে মাম্মা বলে অথবা বউ বলে। বউ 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 মানে হচ্ছে মা উড়িষ্যাতে, ওড়িয়াতে। তাহলে ওয়াইফকে কি বলে? ওয়াইফ কে মানে কেউ যদি এ বলে তাকে ভারিজা বলে, ভারিজা। भारिजा बले। इदानीं क्रियापदम् युवकः गच्छति। युवकः किं करोति? युवकः किं करोति? युवकः गच्छति। युवकः गच्छति। बालकः आगच्छति। बालकः किं करोति? आगच्छति आगच्छति आगच्छति। छात्रः पठति। छात्रः किं करोति? छात्रः पठति। छात्रः पठति। शिक्षकः पश्यति। शिक्षकः किं करोति? शिक्षकः शिक्षकः दृश्यते। पश्यति। शिक्षकः पश्यति। छात्रः किं करोति? छात्रः पठति। छात्रः पठति। शिक्षकः किं करोति? शिक्षकः पश्यति। पश्यति। छात्रा लिखति। छात्रा किं करोति? छात्रा लिखति। छात्रा लिखति। अभिनेत्री खादति। अभिनेत्री किं करोति? खादति खादति। अभिनेत्री खादति। युवकः पिबति। युवकः किं करोति? युवकः पिबति। युवकः पिबति। युवकः पिबति। बालकः क्रीडति। बालकः किं करोति? बालकः क्रीडति। क्रीडति। एतत् सर्वं किमस्ति? क्रियापदम्। युवकः हसति। युवकः किं करोति? युवकः हसति। हसति। बालिका किं करोति? बालिका क्रन्दति। बालिका क्रन्दति। बालिका क्रन्दति। युवकः किं करोति? चालयति। किं करोति? चालयति। चालयति। युवकः किं करोति?
चालयति। युवती किं करोति? नमति नमति अथवा प्रणमति। युवती किं करोति? प्रणमति। प्रणमति प्रणमति। युवकः किं करोति? धावति धावति धावति। युवकः धावति। सः धावति। धावति। बालकः किं करोति? तरति। किं करोति? बालकः तरति। तरति। शिशुः तरति। शिशुः किं करोति? शिशुः शिशुः तरति। तरति। शिशुः तरति। किं करोति? प्रक्षालयति बालिका प्रक्षालयति। किं करोति? प्रक्षालयति। लयति प्रक्षालयति। किं करोति? पचति। पचति पचति। किं करोति? पचति। युवकः किं करोति? चरति आरोहति। किं करोति? आरोहति आरोहति। किं करोति? आरोहति। विमानं विमानं किं करोति? स्थापयति अवरोहति। अवतरति। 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 विमानं किं करोति? विमानं अवतरति। विमानं अवतरति। किं करोति? गायति गायति। किं करोति? गायति। युवकः किं करोति? पतति। किं भवति युवकस्य? युवकः पतति। युवकः पतति। युवकः उत्तिष्ठति। युवकः उपविशति। उपवेशति उत्तिष्ठति उपविशति। स्पष्टम्? तर्हि एतानि भवन्ति क्रियापदानि। एतानि कानि भवन्ति? हरि ओम्। कानि भवन्ति? क्रियापदानि। तर्हि क्रियापदानि कानिचन क्रियापदानि। तर्हि किं किं क्रियापदः? लिखति, गच्छति, आगच्छति, गायति, प्रक्षालयति, अनन्तरं पिबति, रक्षति, भ्रमति। एवं भवन्तः कानिचन क्रियापदानि वदन्तु। किं भवेत् तत्र? सब्जेक्ट् भवेत्, अनन्तरं वर्ब् भवेत्। यथा गणेशः गायति, देवदत्तः उपविशति, यज्ञदत्तः उत्तिष्ठति। एवं सब्जेक्ट एवं वर्ब। शिशुः चन्द्रं पश्यति शिशुः चन्द्रं पश्यति चन्द्रं पश्यति। इदानीम् ऑब्जेक्ट मास्तु, कर्मपदं मास्तु, केवलं क्रियापदं कर्ता च भवतु। बालकः स्नाति बालकः स्नाति। सम्यक्। इतोपि अहं लिखामि इतोपि आरो बोलून। अहं ग्रन्थं पठामि। अहं पठामि। अस्तु। रामः धावति रामः धावति रामः धावति।
छात्रः जननी विद्यालयं प्रक्षालयति। गच्छति। छात्रः विद्यालयं गच्छति। छात्रः विद्यालयं गच्छति। जननी द्रव्यं प्रक्षालयति। जननी प्रक्षालयति, द्रव्यं मास्तु। इतोपि आम्रं पतति। आम्रं पचति। पतति। कः पठति? आम्रं पतति। आम्रं पतति, आम्रं पतति, सम्यक्। तर्हि बालकः गच्छति, बालकः पठति, बालकः लिखति, बालकः खादति, बालकः पिबति। अहं गच्छामि, अहं गच्छामि, अहं पठामि। बालकः लिखति, अहं लिखामि। लिखामि। बालकः खादति, अहं खादामि। खादामि। बालकः पिबति, अहं पिबामि। पिबामि। बालकः क्रीडति, अहं क्रीडामि। सैनिकः रक्षति, अहं रक्षामि। रक्षामि। मित्रं भ्रमति, अहं भ्रमामि। भ्रमामि। शिक्षकः दर्शयति, अहं पश्यामि। दर्शयामि, दर्शयामि। अहं दर्शयामि। युवकः आरोहति, अहं आरोहामि। आरोहामि। रमेशः अवतरति, अहं अवतरामि। अवतरामि। यानं गच्छति, अहं गच्छामि। गच्छामि। एवं भवन्तः एवं वाक्यानि कानिचन वदन्तु। यत्र प्रथमपुरुषः भवेत्, उत्तमपुरुषश्च भवेत्। एकवचनं। वदन्तु। श्रूयते वा? आं महोदय। वदन्तु। सा हसन्ति, अहं हसामि। सा हसति, अहं हसामि। अस्तु। इतोपि वदन्तु। शिक्षकः पाठयति, अहं पाठयामि। सम्यक्। जननी पचति, अहं पचामि। जननी पचति, अहं पचामि। अस्तु, उत्तमम्। इतोपि वदन्तु। बालकः तरति, अहं तरामि। बालकः तरति, अहं तरामि। इतोपि शिक्षकः उपविशति, अहम् उपविशामि। शिक्षकः उपविशति, अहम् उपविशामि। नर्तकी नृत्यति, अहं नृत्यामि।
नर्तकी नृत्यति अहं नृत्यामि। सम्यक्। इतोपि গায়কः গায়তি হুম, अहम এটা স্যার কি হবে গিয়ামি হবে गायामि। গায়ামি अहम गायामि सौमीजी वदतु। बालकः गच्छति अहं गच्छामि। हम्म, बालकः हम्म, पठति अहं पठामि। बालकः हम्म। लिखति अहं लिखामि। तत्तु बालकः अत्र अस्ति, भवती किञ्चित् स्वयं वदतु। এগুলো তো এখানে আছে, আপনি কিছু নিজের থেকে বলুন। बालकः उपविष्टति अहम् उपविष्टामि। बालकः खादति अहं खादामि। बालकः হুম, उत अर्णव महोदय अस्ति वा? आरक्षकः धावति अहं हम्म, धावयामि। हम्म, आरक्षकः धावति अहं धावामि। इतोपि बालकः वायु गच्छति अहं गच्छामि, भवान् गच्छतु। भवान् गच्छतु মানে বালকটি যাচ্ছে, আমি যাচ্ছি, আপনি যান, আপনি যান। बालकः पठति अहं पठामि, भवान् पठतु। गच्छति गच्छामि अत्र वर्तमानकालः अस्ति, परन्तु गच्छतु पठतु इत्यादि इत्यत्र किमस्ति? लोट् लकारः अस्ति। कः लकारः अस्ति? कः लकारः अस्ति? लोट् लकारः। अर्थात् अयं लकारः आदेशार्थे, उपदेशार्थे, आज्ञार्थे, आमन्त्रणार्थे, निमन्त्रणार्थे च भवति। अवगच्छति? बालकः लिखति अहं लिखामि, भवान् लिखतु। बालकः खादति अहं खादामि, भवान् किं भवति? भवान् खादतु खादतु। बालकः पिबति अहं पिबामि, भवान् पिबतु। पिबतु। बालकः क्रीडति अहं क्रीडामि, भवान् क्रीडतु। क्रीडतु। सैनिकः रक्षति अहं रक्षामि, भवान् रक्षतु। रक्षतु। सः पश्यति अहं पश्यामि, भवान् पश्यतु। पश्यतु। सः नमति अहं नमामि, भवान् नमतु। नमतु। तर्हि बालकः गच्छति, सः गच्छति, एषः गच्छति, कः गच्छति, भवान् गच्छति, अहं गच्छामि, अहं गच्छामि। बालिका गच्छति, सा किं भवति? सा
सा गच्छति, गच्छति एषा गच्छति, का गच्छति, भवती गच्छति, किन्तु अहम् अहं गच्छामि गच्छामि, अहं गच्छामि। वाहनं गच्छति, तद् गच्छति, एतद् गच्छति, किं गच्छति, अहम अहम क्या वे गच्छामि। गच्छामि অর্থাৎ পুংলিঙ্গ স্ত্রীলিঙ্গ বা নপুংসক লিঙ্গ হোক না কেন সেখানে অহম বাদ দিয়ে যা থাকবে সেখানে কি হচ্ছে গচ্ছতি একবচনে, কিন্তু অহম থাকলে কি হবে গচ্ছামি। বোঝা গেল? স্পষ্টম? आं महोदय হুম? स्पष्टमस्ति? इदानीम् अस्माकं समयः जातः अस्ति। इदानीं भवतां यदि कापि जिज्ञासा अस्ति चेत् पृच्छतु। 5 निमेषाः सन्ति। जिज्ञासा अस्ति चेत् पृच्छन्तु। ततः अग्रे अग्रिमे वर्गे पश्यामः। जिज्ञासा अस्ति? नास्ति। नास्ति? कापि जिज्ञासा नास्ति? हम्म? न सर्वं स्पष्टमस्ति? आं महोदय अस्तु तर्हि वदन्तु निकटार्थे निकटार्थे कस्य सर्वनाम्नः प्रयोगः भवति? निकटार्थे कस्य सर्वनाम्नः प्रयोगः भवति? एतत् एतत्। सम्यक्। दूरार्थे तत् दूरार्थे तत्। अस्तु सम्यक्। तर्हि अद्य वयम् अत्रैव विरमामः। पुनः कदा वर्गः अस्ति? पुनः कदा अस्ति? अष्टमे अस्ति। अष्टमे तु पूजा नास्ति खलु? अष्टमे पूजा नास्ति। पुनः पञ्चदशे पूजा अस्ति वा? हरि ओम्। आं पञ्चदशे पूजा अस्तु तर्हि पुनः अष्टमे अस्माकं वर्गः भविष्यति खलु? हरि ओम्। आमां तर्हि अष्टमे अस्माकं पुनः वर्गः भविष्यति। अवगच्छन्ति सर्वे? किञ्चित् किञ्चित् संस्कृतम् अवगच्छन्ति? आं महोदय सौमी महोदय भवती अवगच्छति संस्कृतं किञ्चित्? किञ्चित् अवगच्छामि। किञ्चित् अहम् अवगच्छामि। सम्यक्, उत्तमम्। अहम् अवगच्छामि। विपन्निताजी भवती अवगच्छति? किञ्चित् अवगच्छामि। उत्तमम्। अर्णव महोदय भवान् अवगच्छति? अर्णव महोदय अस्ति वा? স্যার নেটওয়ার্ক খুব উইক আছে, মানে খুব কেটে কেটে আসছে কথা। আচ্ছা, নেটওয়ার্ক উইক আছে তো কি হবে সংস্কৃতে? अन्तर्जाल समस्या अस्ति। अन्तर्जाल समस्या अस्ति। सम्यक्। भोलानाथ महोदय भवान् अवगच्छति? हा अहमपि किञ्चित् किञ्चित् अवगच्छामि। सम्यक्, उत्तमम्। चित्रिता महोदय? आं महोदय।
उत्तमम्। अस्तु तर्हि अत्रैव वयं विरमामः। सर्वेभ्यः शुभकामनाः। शुभरात्रिः। धन्यवादाश्च। धन्यवाद। शुभरात्रि। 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 नमो नमः।